शंभो शंकर। ओम नमः शिवाय। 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 भवाय चंद्रचूडाय भवाय चंद्रचूडाय निर्गुणाय गुणात्मने निर्गुणाय गुणात्मने कालकालाय रुद्राय कालकालाय रुद्राय नीलग्रीवाय मंगलम् नीलग्रीवाय मंगलम् वृषारूढाय भीमाय वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च व्याघ्रचर्माय पशूनां पतये तुभ्यं पशूनां पतये गौरीकान्ताय मङ्गलम् गौरीकान्ताय मङ्गलम् भस्मोदूलितदेहाय भस्मोदूलितदेहाय नागयज्ञोपवीतिने नागयज्ञोपवीतिने रुद्राक्षामालभूषाय रुद्राक्षामालभूषाय रोमकेशाय मङ्गलम् रोमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने नमो कैलासवासिने सच्चिदानन्दरूपाय सच्चिदानन्दरूपाय रमदेशाय मङ्गलम् रमदेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे सृष्टिसिद्ध्यन्तकारिणे त्र्यम्बकाय शान्ताय त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम् त्रिलोकेशाय मङ्गलम् गङ्गाधराय सोमाय गङ्गाधराय सोमाय नमो हरिहरात्मने नमो हरिहरात्मने उग्राय त्रिपुरग्नाय उग्राय त्रिपुरग्नाय वामदेवाय मङ्गलम् वामदेवाय मङ्गलम् सद्यो जाताय सर्वाय सद्योजाताय सर्वाय भव्यज्ञानप्रदायिने भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यम् ईशानाय नमस्तुभ्यम् पञ्चवक्त्राय मङ्गलम् पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय सदाशिवस्वरूपाय नमः तत्पुरुषाय च नमः तत्पुरुषाय च अघोराय च घोराय अघोराय च घोराय महादेवाय मङ्गलम् महादेवाय मङ्गलम् महादेवस्य देवस्य महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकम् यः पठेत् मङ्गलाष्टकम् सर्वार्थसिद्धिमवाप्नोति सर्वार्थसिद्धिमवाप्नोति स यज्ञं तत्परम् तथा यज्ञं तत्परम् शिवो